शारदा शारदाम्भोज वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात्। प्रियाः श्रोतारः, अभिवादये। ईशत्व मुख्याष्ट सिद्धि प्रदात्रीं गीर्वाणीं वावन्दित्वा अद्य खलु सदैव सारस्वत सपर्यायां विद्यमानानां समेषां संस्कृत समुपासकानां चित्ततोषाय ज्ञान विज्ञान संस्कृति संगमस्य संस्कृत साप्ताहिक्याम् अहं निधि झाः हृदयपूर्वकं प्रणतिततिं समर्पयामि। चलेम संस्कृत सौन्दर्य सागरस्य रसास्वादनाय। आधुनिक जगति संस्कृतस्य भूमिका केवलम् ऐतिहासिकी न, इयं सुरभाषा प्रतिदिनं जीवनोपयोगिनी। अतः यामः सुभाषित रसपानेन कार्यक्रमं प्रति तदिदं श्रावयति अस्मदीया सहयोगिनी ऋचा। अंगम गलितं फलितं मुंडं दशन विहीनं जातं तुंडं वृद्धो याति गृहीत्वा दंडं तदपि न मुंचत्याशा पिंडम। अर्थात बूढ़े मनुष्य के सारे अवयव शक्तिहीन हो गए हैं, सिर के सारे बाल सफेद हो गए हैं, मुंह दांत विहीन हो गया है और वह दंड के सहारे से चलता है, फिर भी उसकी आशाएं समाप्त नहीं होती है। धन्यवादाः भवत्यै। सम्प्रति प्रसंग प्रभागस्य समयः, अतः सुनिस्वनैः युवकविना सुवासेन विरचितां रमा रमण स्तुतिम् उपस्थापयति जतिन शर्मा। अयि रसने मम राम रसारस धाम रसारसिते सरसे ऋत समसार रसामृत सार रसालय मालय नाम रसे रसय रसां सरसां सरसां कुरु राम रसां सुतिसार रसे जय जय राम रमा रमणालय शांति सुखालय कांति निधे। रविकुल भूत सुभूत सुभूपति भालि विभासक भाधिपते रघुकुल गर्वित शर्वित गर्वित दानव वृंद नृपाब्धिमणे दशरथ यज्ञ फलागमनागम यज्ञनतागम यज्ञपते जय जय राम रमा रमणालय शांति सुखालय कांति निधे। कपिपति सत्कृत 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 सज्जन सत्कृत सत्यकृते कविवर कोकिल कूजित पूजित निर्जित गर्जित कोपगते श्रमदम पूरित भूरित पोरत भूसुर सेवन निष्ठरते जय जय राम रमा रमणालय शांति सुखालय कांति निधे। अहो अद्भुतोऽयं निनदः, धन्यता वचांसि आविष्करोमि। श्रोतारः, निखिलाखिल जगन्मण्डले साम्प्रतिक समाजे जायमानानां विषयानां ज्ञानमपि अतिमात्रमावश्यकमिति विदितमेव। अतः विनूतन वार्ताभिः ज्ञानमार्गे नयति पुरुषोत्तम शर्मा। सीपी राधाकृष्णनः शुक्रवासरे भारतस्य 15उपराष्ट्रपतिरूपेण पदभारं स्वीकृतवान्। राष्ट्रपतिना द्रौपदी मुर्मू वर्यया राष्ट्रपतिभवने तस्मै पदगोपनीयतायाः शपथवचनं प्रतिज्ञापितम्। प्रधानमन्त्री नरेन्द्र मोदी मॉरिशस देशस्य प्रधानमन्त्री नवीन चन्द्र रामगुलामः च गुरुवासरे वाराणस्यां द्विपक्षीय संवादं कृतवन्तौ। उभाभ्यां 4 सन्धिपत्राणि हस्ताक्षरितानि। नेपाले राजनीतिकोहापोहस्य अनन्तरं प्रशासन विरचने विचारविमर्शो विधीयते। अत्रान्तरे सुशीला कार्की अन्तरिम प्रधानमन्त्रित्वेन प्रचिता।
प्रधानमन्त्री नरेन्द्र मोदी शुक्रवासरे नवदिल्ल्यां ज्ञानभारतम् अन्ताराष्ट्रिय सम्मेलने ज्ञानभारतम् पोर्टल इत्यस्य शुभारम्भम् अकरोत्। अस्य त्रिदिवसीय सम्मेलनस्य विषयः पाण्डुलिपि ऐतिह्य माध्यमेन भारतीय ज्ञानस्य पुनः प्राप्ति विद्यते। साधुवादाः। एतर्हि वयं ज्ञान विज्ञान निदर्शन्याख्ये प्रभागे प्रविशामः। अमुष्मिन् प्रभागे कश्चित् विपश्चित् महाभागः स्वानुभवात्मकैः हितकथनैः अस्माकं पथ प्रदर्शनमाचष्टे इति प्रथितमेव। अद्यास्माकं सन्निधौ योग विषयमवलम्ब्य उपतिष्ठन्ते डॉक्टर संगीता शर्मा। आचार्याः गीर्वाणीं संसेवमानाः वरीवृत्यन्ते। एताभिः सह सम्भाषयितुमहं प्रार्थये सहयोगिनम् अस्माकं सुरेश चन्द्र शर्मा महोदयम्। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। प्रियाः सुरभारती समुपासकाः श्रोतारः, साक्षात्कार प्रभागे अद्य संवाद विषयो वर्तते योग इति। योग विषये संवादाय आकाशवाण्याम् अद्य अस्माभिः सह समुपस्थिता दिल्लीस्थे जामिया मिलिया इस्लामिया विश्वविद्यालये सहायकाचार्या डॉक्टर संगीता शर्मा। संगीता वर्यायाः आकाशवाणी पक्षतः अहं सुरेश चन्द्र शर्मा हार्दिकम् अभिनन्दनं स्वागतं च करोमि। सर्वेभ्यः नमस्कारः। आकाशवाण्याः सर्वेषां सदस्यानां हार्दिकम् अभिनन्दनम्। तेषां साहाय्येन एव रेडियो द्वारा संस्कृत समाचारः प्रसार्यते। अस्मिन् कार्यक्रमे अहं डॉक्टर सुरेश शर्मा महोदयम् अपि अभिनन्दामि। मान्यवर्या, संवाद प्रभागस्य एतस्य प्रथमे अंशे प्रश्नः यत् योग विषये भवत्याः प्रथमः अनुभवः कीदृशः आसीत्, कृपया ज्ञापयन्तु। आम्, मम योगयात्रायाः आरम्भः अतीव स्मरणीयः आसीत्। मम योगाभ्यासः प्रायः 20 वर्षेभ्यः पूर्वम् आरब्धः। तदा अहं विद्यालये पठामि स्म, तथा च शारीरिक स्वास्थ्यमेव मम मुख्य लक्षणमासीत्। आदौ केवलं स्वास्थ्यस्य कारणेन अहं योगशालां गतवती। अहं चिन्तितवती यत् योगः केवलं कश्चन शारीरिक व्यायामः इति। किन्तु मम प्रथमदिने एव यदा आचार्येण प्राणायामं कारितः, तदा मम सर्वः भ्रमः दूरं गतः। श्वास प्रश्वासयोः अवधानं दत्त्वा यदा अहं शान्ततया उपविष्टवती, तदा मम मनः अभूतपूर्वं शान्तम् अभवत्। तदनन्तरम् आसनानाम् अभ्यासं कृतवती। तत्पश्चात् मम शरीरं जडमिव भासते स्म, किन्तु तस्मिन् दिने मया शरीरे एक नवीना ऊर्जा अनुभूता। अतः संक्षेपेण कथयामि चेत् मम योगे प्रथमः अनुभवः केवलं शारीरिक न अस्ति, अपितु स एक आध्यात्मिकः स्पर्शः आसीत्। मम जीवनस्य परिवर्तनबिन्दुः अहं कथितुं शक्नोमि यत् योग अभ्यासात् एव अभवत्। सम्यक् महोदया, सम्प्रति प्रश्नः यत् योग विषये पातञ्जलि योग सूत्रस्य प्रमुखं महत्वपूर्णं च स्थानं, भवत्याः योग सूत्र विषये संक्षिप्ताः विचाराः। आम्, अवश्यम्। महर्षिः पतञ्जलि योगदर्शनस्य प्रणेता अस्ति। तस्य योगसूत्राणि मानवमनसः गहनं विश्लेषणं कुर्वन्ति। पतञ्जलिः योगस्य परिभाषां केवलम् एकेन सूत्रेण दत्तवान्, योगश्चित्तवृत्तिनिरोधः। अस्य अर्थः अस्ति यत् योगः चित्तस्य वृत्तीनां निरोधः अर्थात् नियन्त्रणम् अस्ति। चित्तवृत्ति किं भवति? अस्माकं मनसि निरन्तरं ये विचाराः, भावनाः, स्मृतयः, कल्पना च चलन्ति, ता एव वृत्तयः। यदा एता वृत्तयः शान्ता भवन्ति, तदा मनुष्यः स्वस्य वास्तविकं स्वरूपं ज्ञातुं शक्नोति। एतं निरोधं प्राप्तुं पतञ्जलि अष्टाङ्गयोगस्य मार्गं दर्शयति। एते 8 अङ्गाः सन्ति, यम नियमाः। एते सामाजिक वैयक्तिक आचार विचाराः सन्ति, ये जीवनस्य आधारं निर्मन्ति, यथा अहिंसा, सत्यं, शौचं, सन्तोषः च। आसनम् एतत् शरीरं स्थिरं सुखं च करोति, येन ध्यानेन बाधा न भवेत्। प्राणायामः अनेन श्वासस्य नियन्त्रेण प्राणशक्तिः नियन्त्रिता भवति, मनः च शान्तं भवति। अपि च प्रत्याहारः अयम् इन्द्रियाणि बाह्यविषयेभ्यः निर्वर्तयितुम् अभ्यासः अस्ति।
अपि च धारणा अस्ति मनसः एकाग्रतायाः आरम्भः। यत्र चित्तम् एकस्मिन् विषये केन्द्रितं क्रियते, ध्यानमध्ये धारणा प्रगाढा भवति, अपि च समाधि मध्ये योगस्य अन्तिमा अवस्था अस्ति, यत्र व्यक्तिः परमात्मना सह एकत्वम् अनुभवति, अपि च कैवल्यम् अनुभवति। अतः पतञ्जले योगः केवलम् आसनं प्राणायाम पर्यन्तं सीमितः नास्ति, अपि तु सः एकः सम्पूर्णः जीवनमार्गः अस्ति, यः अस्मान् शारीरिकात् मानसाय, मनसात् च आध्यात्मिक स्तराय नयति। मान्यवर्याः, योग नाम केवलं शारीरिक व्यायाम एव न, अपि तु चित्तशुद्धये मानसिक स्वास्थ्य विषये अपि महत्वपूर्णम् इत्यस्मिन् विषये श्रोतॄन् कृपया ज्ञापयन्तु। एतत्तु अक्षरशः सत्यम्। मम मते तु योगस्य मुख्यं लक्ष्यं चित्तशुद्धिः एव अस्ति, शरीरं तु केवलं माध्यमम्। यदा वयं विभिन्नम् आसनं कुर्मः तदा शरीरस्य बलं, नमनीयता, स्वास्थ्यं च वर्धते। एतत् सत्यम्, किन्तु योगस्य वास्तविकः प्रभावः तदा दृश्यते यदा वयं श्वासस्य, मनसः च उपरि कार्यं कुर्मः। अहं स्वानुभवेन कथयामि। यदा अहं प्राणायामं, ध्यानं च कुर्वती आसम्, तदा अहं स्पष्टतया अनुभवं यत् मम मनः अपि निर्मलं भवति। अनेन मम क्रोधः शान्तः भवति, चिन्ता न्यूनता गच्छति, तथा च आन्तरिकं स्थैर्यं प्राप्यते। यथा वयं प्रतिदिनं शरीरं स्नानेन स्वच्छं कुर्मः, तथैव ध्यानरूपी स्नानेन मनसः मलाः अर्थात् नकारात्मक विचाराः दूरीभवन्ति। वस्तुतः आसनानि अपि चित्तशुद्धौ साहाय्यं कुर्वन्ति। यदा वयं कठिनम् आसनं साधयामः तदा अस्माकं सहनशीलता, एकाग्रता च वर्धते। अतः मम दृष्ट्या योगः शरीरस्य, मनसः च मध्ये एकः सेतुः अस्ति। स केवलं शरीरस्य रोगाणां निवारणं न करोति, अपि तु मनसः विकाराणाम् अपि सर्वोत्तम औषधमस्ति। योगेन एव वयं चित्तस्य शुद्धिं प्राप्य जीवनस्य वास्तविकम् आनन्दम् अधिगन्तुं शक्नुमः। आदरणीय महोदये, अद्यतन जीवने व्यस्त समाजे च योगः केन प्रकारेण सर्वोत्तम औषधिरूपेण स्थानं सन्धारयति? योगस्य स्थानं कीदृशं? कृपया ज्ञापयन्तु। अद्यतन जीवने योगस्य स्थानं न केवलं महत्वपूर्णम्, अपि तु अनिवार्यमस्ति इति अहं मन्ये। पश्यन्तु, अद्य सर्वे जनाः स्वकार्येषु निमग्नाः सन्ति। तेषां जीवने वेगः अस्ति, किन्तु शान्ति नास्ति। अस्मिन् वेगयुक्ते समाजे तनावः, चिन्ता, अवसादः इत्यादयः मानसाः रोगाः वर्धन्ते। जनानां समीपे धनम् अस्ति, सुविधाः सन्ति, किन्तु स्वास्थ्यं, सुखं च नास्ति। अस्यां स्थितौ योगः एव अमृतसदृशः उपायः अस्ति। योगः अस्मान् अस्याः धावन्याः किञ्चित् विरामं ददाति। यदि कश्चित् व्यक्ति प्रतिदिनं केवलं 20 निमेषान् अपि योगाय ददाति, तर्हि सः महान् परिवर्तनम् अनुभवितुं शक्नोति। अहं मन्ये यत् योगः आधुनिकजीवनशैल्याः दुष्परिणामेभ्यः रक्षितुम् एकं सुरक्षाकवचम् एव अस्ति। स न केवलम् अस्मान् शारीरिक मानसिक रूपेण स्वस्थं करोति, अपि तु जीवनं कथं जीवेम इति अपि शिक्षयति। अद्य जीवने योगविलासः न, अपि तु आवश्यकता अस्ति। स स्वस्थ समाजस्य निर्माणाय एकः अनिवार्य घटकः अस्ति इति। भवत्या योग विषये प्रतिपादितैः शास्त्रविदवचोभिः वयम् अनुगृहीताः धन्याः। पौनः पुण्येन भवत्यै हार्दाः धन्यवादाः, सादरं प्रणामाः, नमो नमः। सर्वेभ्यः श्रोतृभ्यः धन्यवादः, सर्वेभ्यः नमस्कारः। जयतु भारतं, जयतु संस्कृतम्। अहो कृतार्थाः वयं सत्यपूतां विद्वद्वाणीं श्रावं मोमोत्ति खलु मे चित्तम्। विद्वत् प्रवराय वाक्कुसुमैः धन्यताम् अहं निगदामि। साम्प्रतं वयं संस्कृत दिग्दर्शन प्रभागे वर्तामहे। सुरभाषायाः सेवा निःशेष विश्वस्य प्रधान कर्तव्यं विद्यते इति अनूनकमपि संसारं संस्कृत सेवार्थं प्रचोदयितुम् अस्माभिः संस्कृत व्रतिभिः कृतानि सुदर्शनानि कृत्यानि दृष्टान्तरूपेण अन्येषाम् उपकाराय इह कथ्यते। तदिदं प्रकटयति अस्मदीया सहयोगिनी सुषमा कुमारी।
कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालये तंत्र परेड शिविरः प्रवर्तमान वर्षाय सहभागितायै राज्यस्तरीय प्रतियोगितायाः कृते विश्वविद्यालय स्तरीय चयन प्रतियोगिता सम्पन्ना जाता। दिल्ली प्रान्ते विदुषी समूहे एकदिवसीया राष्ट्रिय संगोष्ठी महिलाः जातक पालक एवं तारक विषयम् आलक्ष्य सुसम्पन्ना जाता। अत्र संरक्षिका प्रोफेसर संध्या राठौरः, आचार्य हंसराज महाविद्यालय एवं अध्यक्षा विदुषी समूह दिल्ली प्रान्तस्य उपस्थितौ भविष्यतः। अत्र एतदर्थं जूम मीटिंग इत्यपि लिंक अपि प्रेषितम्। उत्तर प्रदेशे संस्कृत संस्थाने लखनऊ द्वारा आयोजित संस्कृत प्रतिभा अन्वीक्षण इत्यस्याः कृते राज्यस्तरीय प्रतियोगितायाः प्रथम चरणे उद्घाटन सत्रे मुख्य अतिथिः श्री अवनीश अवस्थी एका लघु बालिकायाः संस्कृत वाचने अन्या बालिकायाः च गीत पाठनेन भूरि प्रभावितो जातः। कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयीय शोधशास्त्रिणां कृते 10 दिवसीय सम्भाषण शिविरः गुरुवासरात् प्रारब्धः। ग्रहण धारण पटूनां बालानामपि संस्कृत भाषा विषयिणी प्रवृत्तिः स्यादिति संवर्धनाय चित्ताकर्षक गाथाभिः उपस्थितः विद्यते गणेशः हेगडे। शीर्षकम् अस्ति वृक्षाः। वने वने निवसन्तो वृक्षा वनं वनं रचयन्ति वृक्षाः। शाखादोलासीना विहगास्तैः किमपि कूजन्ति वृक्षाः। पिबन्ति पवनं जलं सन्ततं साधुजना इव सर्वे वृक्षाः। स्पृशन्ति पादैः पातालं च नभः शिरस्सु वहन्ति वृक्षाः। पयोदर्पणे स्वप्रतिबिम्बं कौतुकेन पश्यन्ति वृक्षाः। प्रसार्य स्वच्छाया संस्तरणं कुर्वन्ति सत्कारं वृक्षाः। अहो दिव्यं, बालाः आनन्दोल्लासिताः इति भावयामि। संस्कृत मातुः सेवार्थं भाषा ज्ञानमेव प्राथमिकम् आचरणम् इति निश्चिन्त्य कैश्चित् भाषानुवादैः अत्र आत्मानं व्यापारयति ललितः मोहन तिवारी। प्रथमं वाक्यमस्ति हिंदी दिवसः प्रतिवर्षं सितंबर मासस्य 14 दिवसे आयोज्यते। हिंदी दिवस प्रतिवर्ष सितंबर मास की 14 तारीख को मनाया जाता है। ओडिया भाषा में हिंदी दिवस प्रतिवर्ष सेप्टेम्बर मास 14 तारीखे मना जाए। द्वितीयं वाक्यमस्ति अस्मिन् दिवसे हिंदी भाषा राजभाषा रूपेण स्वीकृता आसीत्। इस दिन हिंदी भाषा को राजभाषा के रूप में स्वीकार किया गया था। ओडिया भाषा में एहि दिन हिंदी भाषा को राजभाषा रूपरे स्वीकार करा जायथिला। तृतीयं वाक्यमस्ति हिंदी दिवसे विविधाः कार्यक्रमाः आयोज्यन्ते। हिंदी दिवस पर विभिन्न कार्यक्रमों का आयोजन होता है। ओडिया भाषा में हिंदी दिवसरे विभिन्न कार्यक्रमर आयोजन करा जायथाय। चतुर्थं वाक्यमस्ति अस्मिन् दिवसे जनाः हिंदी भाषायाः प्रसारार्थं प्रतिज्ञां कुर्वन्ति। इस दिन लोग हिंदी के प्रचार प्रसार का संकल्प लेते हैं। ओडिया भाषा में एहि दिन लोके हिंदीर प्रचार प्रसार लागी संकल्प नैथान्ति। पंचमं वाक्यमस्ति हिंदी साहित्ये महान्तः लेखकाः कवयः च स्वयोगदानं प्रदत्तवन्तः। हिंदी साहित्य में महान लेखकों एवं कवियों ने अपना योगदान दिया है। ओडिया भाषा में हिंदी साहित्य रे महान लेखकगण एवं कविगण माने निजर अवदान दैच्छन्ति। धन्यवादाः। ज्येष्ठाः प्रेष्ठाः श्रोतृवृन्दाः, कार्यक्रमः उपसंहारस्य सोपाने वर्वर्ति। कार्यक्रमस्य विषये तत्र भवतां प्रतिपुष्टिः अस्माकं सन्मार्गदर्शिका भवति। अतः sanskritsaaptahiki@gmail.com संकेते स्वाभिप्रायं विविच्य अस्मान् उद्बोधयन्तु इति प्रार्थयमाना पुनः प्रत्यग्रे अभिनव विषयैः सह मिलामः इति ब्रुवाणा धन्यतां विनिवेद्य अहं भवतां निधिजाः विरमामि। जियात् गीर्वाण भारती।